ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। सर्वेभ्यो नमो नमः। साम्प्रतं लघुसिद्धान्तकौमुद्याः अजन्तपुल्लिङ्गप्रकरणे सूत्रमस्ति सर्वादीनि सर्वनामानि। सर्वादीनि सर्वनामानि। पाणिनेः एषा प्रक्रिया भवति यत्र बहूनां कृते यत्किमपि कथनीयमस्ति चेत् तत्र एकः गणपाठविधा भवति। सर्वादि गणः अस्ति। तत्र बहूनां पदानाम् अथवा बहूनां शब्दानां निवेशः भवति। अनेनैव प्रकारेण यथा चादिगणः सर्वादिगणः अन्ये अनेनैव प्रकारेण सूत्रेषु एषा प्रक्रियापि आगच्छति। एषा प्रक्रियापि सॉफ्टवेयर रूपेण एव वर्तते। यथा प्रत्याहार प्रक्रिया अस्ति, वर्णद्वयेन बहूनां वर्णानां संज्ञानं जायते, वैशिष्ट्येन जायते। तत्र भ्रमः न भवति, स्पष्टता भवति। पारदर्शी प्रक्रिया पाणिनेः प्रक्रिया। तदनुगुणमेव गणपाठेषु अपि अस्ति। यथा सर्वादिगणे के शब्दाः तत्र वयं चिन्तयामश्चेत् सर्व, विश्व, उभ, उभय, डतर, डतम, अन्य, अन्यतर, इतर, त्वत्, त्वा, नेम, सम, सिम, पूर्व, परावर, दक्षिणोत्तरा, पराधराणि, व्यवस्थायाम संज्ञायाम्, स्वमज्ञातिधनाख्यायाम्, अंतरं बहिर्योगोपसंव्यानयोः, त्यद तद यद एतद इदम् अदस् एक द्वि युष्मद् अस्मद् भवतु किम् इति अस्मिन् सूत्रे सर्वमेव स्पष्टतया तत्र लिखितं। यद्यपि तत्र निर्देशः एव सामान्यतया क्रियते, तथापि अत्र अस्माकं सौकर्याय तत्र स्पष्टमेव सर्वं लिखितं। तत्र किमस्ति? सर्वादीनि सर्वनामानि। सूत्रमस्ति सर्वः आदिः येषां तानि। सर्वः आदिः येषां तानि। तो अत्र किमस्ति? बहुव्रीहि समासः अस्ति। सर्वः आदिः येषां तानि सर्वादीनि। तानि कानि? तानि सर्वादीनि प्रथमान्तम्। सर्वनामानि प्रथमान्तम्। तो सर्वादीनि सर्वनामसंज्ञकानि भवन्ति। या संज्ञा सा फलवती। तो संज्ञायाः फलं निश्चितमस्ति, फलं भवत्येव। अतः सर्वादीनि सर्वः आदिः येषां। तो सर्वः आदिः येषां तानि सर्वाण्यपि शब्दानि। सः समग्रमपि समग्रोऽपि गणः सर्वादिगणः। तस्मिन् गणे यानि पदानि तानि सर्वाण्यपि सर्वनामसंज्ञकानि भवन्ति। जो शब्द सर्वादिगण में पढ़े गए हैं वे सब सर्वनाम संज्ञक होते हैं। तो अत्र के पठिताः तत्र भवद्भिः सर्वमेव स्पष्टरूपेण न इदानीं
मया इतः सर्वे प्रदर्शिताः। पुनः एकवारं यदि अपेक्षा अस्ति चेत् सर्व विश्व उभय डतर डतम अन्य अन्यतर इतरत्वा नेम सम सिम पूर्व परावर दक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायाम स्वमज्ञाति धनाख्यायाम अंतरम बहिर्योगोपसंव्यानयोः त्यद तद यत एतत् इदम अदस् एक द्वि युष्मद् अस्मद् भवतु किम् अस्तु इमानि सर्वाण्यपि सर्वनाम संज्ञकानि भवन्ति। एतेषां सर्वेषां शब्दानां सर्वनाम संज्ञा भवति। सर्वनाम संज्ञायाः फलं किम्? तो सर्वनाम संज्ञायाः फलं किम्? तो अत्र किमस्ति? अत्र तावत् पूर्वं तो उभय डतर डतम इत्यादयाः शब्दाः सन्ति। अनन्तरं किम् आगच्छति? पूर्व परावर दक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायाम संज्ञा भिन्न असंज्ञायाम संज्ञा भिन्न व्यवस्था अर्थ में संज्ञा से भिन्न व्यवस्था के अर्थ में यदि पूर्व पर अवर दक्षिण उत्तर अपर अधर शब्द हों तो वो सर्वादि गण में गणना की जाती है, लेकिन संज्ञा में यदि हैं तो नहीं की जाएगी। अतः इन 7 शब्दों की उक्त अर्थ में सर्वनाम संज्ञा होती है, व्यवस्था अर्थ में होगी, लेकिन संज्ञा अर्थ में नहीं होगी। जब इनका संज्ञा के लिए प्रयोग किया जाएगा तो इनकी सर्वनाम संज्ञा नहीं होगी। जब व्यवस्था अर्थ में किया जाएगा, अतएव साक्षादेव उक्तम पूर्व पर अवर दक्षिण उत्तर अपर और अधर एते सप्त न पूर्व पर अवर दक्षिण उत्तर अपर और अधर इन 7 शब्दों की या 7 इन 7 शब्दों की व्यवस्था अर्थ में यदि इन 7 शब्दों का प्रयोग किया जाएगा तर्हि एतेषां सर्वनाम संज्ञा भविष्यति। यदि नाम अस्ति असंज्ञा संज्ञायाम यदि अस्ति तेरी असंज्ञायाम अर्थात संज्ञा भिन्ने सति संज्ञा में इनका प्रयोग होगा तो सर्वनाम संज्ञा नहीं होगी, और संज्ञा भिन्न यदि व्यवस्था अर्थ में इनका प्रयोग होगा तो एतेषां सर्वेषां सर्वनाम संज्ञा भविष्यति। स्वम अज्ञाति धनाख्यायाम स्वम, तो यदि स्व शब्द का अर्थ धन और ज्ञाति बंधु हो तो उस अवस्था में सर्वाधिगण माना जाएगा। धन और आख्या स्वम अज्ञाति स्वम स्वम ज्ञाति धनाख्यायाम धन स्वम, यदि स्व शब्द का अर्थ धन और जाति अर्थात बंधु बांधव वाचक होगा तो इस स्थिति में इसे सर्वाधिगण में पठित मान करके स्व शब्द की सर्वनाम संज्ञा होगी। धनवाचक और जातिवाचक यदि स्व शब्द है तो इसकी सर्वनाम संज्ञा होगी। अंतरम बहिर्योगोपसंव्यानयोः, ऐसे ही ये कहते हैं। अंतर शब्द का अर्थ बाहर, अंतर शब्द का यदि अर्थ हम बाहर या पहनने योग्य ऐसा अर्थ होगा तो इसे सर्वाधिगण माना जाएगा। बहिः अंतरम बहिर्योगोपसंव्यानयोः, तो बाहर या पहनने योग्य इस अर्थ में यदि इसका प्रयोग होगा अंतर शब्द का तो उसकी सर्वाधिगण में पठित मान करके उसकी सर्वनाम संज्ञा होगी। इसी प्रकार से त्यद आदि जो शब्द हैं, त्यद तद यद, ये सर्वाधिगण के अंतर्गत हैं, त्यदादि गण हैं। इन सबको त्यदादि मान करके इनको भी सर्वनाम संज्ञा होगी। तो त्यद में सब जो न सारे गण आ जाएंगे। त्यद तद यद इतद इदम अदस एक द्वि युष्मद् अस्मद् भवतु किम, इन सब की सर्वनाम संज्ञा होगी। तो इस प्रकार से आपके कुल शब्द कितने हो गए? 35 हो गए। सर्वाधिगण में जो यहाँ निर्दिष्ट हैं वो कितने हो गए? 35 हो गए। तो 35 इन शब्दों की सर्वनाम संज्ञा होगी। तो आपको क्या है, इसका फल क्या है?
किं फलम, किं प्रयोजनम, किमुद्देश्यम। तो अत्र किमस्ति, सर्वः सर्वौ सर्वे। सर्व शब्द है, सामान्यतया सर्व शब्द की प्रातिपदिक संज्ञा अर्थवत धातुर प्रत्यय प्रातिपदिकम से प्रातिपदिक संज्ञा होकर प्रथमा एक वचन की विवक्षा में सु, तो सर्व सु बन जाएगा और सा का हो जाएगा क्या, रुत। तो अनसा की अनुबंध, अनसा की क्या है, इत संज्ञा। इत संज्ञा के बाद उसका तस्य लोपा से लोप, तो सर्व सा बच गया। सा को सस जुसोरु से रू, फिर पुनः अनुबंध लोप, सर्व र हो गया। यहाँ विराम अवसानम से अवसान संज्ञा करने के उपरांत रा को क्या हो जाएगा, खर अवसानयोः विसर्जन्यः। खरी अवसाने च परे ये विसर्गस्य है ना, रेफस्य विसर्गस्यात्। तो सर्वः इति शब्दस्य तथैव अग्रे अपि आगच्छति, सर्वौ तथैव भविष्यति। सर्व सर्व औ यस्य अर्थवत् धातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञायां सत्यां ततः परं किं भविष्यति, तो औ इति विभक्ति आगच्छति। तो औ सर्व सर्व औ सर्वनाम, तत्र किमस्ति, तत्र एकशेषः भविष्यति। तो एक शेषे कृते सति सर्व औ अनन्तरम् अत्र वृद्धि रेचीति, वृद्धि प्राप्तिः परं प्रथमयोः पूर्वसवर्णः इति सूत्रेण अत्र पूर्वसवर्ण दीर्घे प्राप्ते नादिचि इति सूत्रेण निषेधे कृते अनन्तरं वृद्धि रेचीति वृद्धौ कृते सर्वौ इति सिद्धम्। इदानीम् आगच्छति सर्वशब्दात् प्रातिपदिकात्। प्रथमा बहुवचन विवक्षायां सर्व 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 इत्यादयः जस् जस, तो जस इति प्राप्ति। तो तत्र किं भवति, तो सर्वे इति अस्माकं रूपम् अस्ति, सर्वे। तो अत्र सूत्रम् आगच्छति जसः सी, जसः शी, जसः शी। अस्य अर्थः अदन्तात् सर्वनाम्नो जसः शी स्यात्, अनेकाल्त्वात् सर्वादेशः सर्वे। सूत्रमस्ति जसः सी, जसः इति षष्ठ्यन्तम्, जसः इति षष्ठ्यन्तम् और सी इति शी इति प्रथमान्तम्। तो अनेन प्रकारेण द्विपदमिदं सूत्रम्, जसः शी, जसः स्थाने सी भवति। अत्र किं किम् आगच्छति, अत्र अतोभिस् ऐस् इति सूत्रेण अतः इति पदस्य अनुवृत्तिः, सर्वनाम्नः स्मै इति सूत्रेण सर्वनाम्नः इति पदस्य अनुवृत्तिः भवति। अतः सामान्यतया अस्य अर्थः अस्ति सर्वनाम संज्ञक अदंत शब्द से परे जस के स्थान में सी आदेश होता है। अदंत सर्वनाम्नः अदंतात् सर्वनाम्नो जसः सी स्यात्, जसः सी स्यात्। तो अदंत सर्वनाम से परे जस के स्थान में सी आदेश होता है। अस्य अयम् अभिप्रायः। अतः अत्र जस स्थाने सी इति कृते सति तो सर्व जस् आसीत्, इदानीं सर्व सी अनुबंध लोपे कृते सति। यद्यपि पूर्वमपि जस् सर्व इति अस्ति, बहुवचन विवक्षायां जस् इति विभक्ति, तो सर्व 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 जस्, तत्र स्वरूपाणाम् एक शेष एक विभक्तो इति सूत्रेण एक शेषे एक एव शिष्यते। अतः सर्व जस्, अत्रापि चुटु इति सूत्रेण जकारस्य संज्ञायां सर्व अस् इति जाते, तत्र सर्व अस् इति जाते अनुबंध लोपे कृते, तस्य लोपा इति लोपे कृते तत्र किं भविष्यति, तो जस् इत्यत्र सकारस्यापि हलन्त्यम् इति सूत्रेण संज्ञा प्राप्तिः भवति। परं सूत्रम् आगच्छति न विभक्तौ तुस्माः। अनेन विभक्तिस्थ यः सकारः, विभक्तिस्थो यः तवर्गः
और विभक्तिस्थो यह मकारः तस्य इत्संज्ञा न भवति। अतः सकारस्य इत्संज्ञाया निषेधे कृते अस् इति अवशिष्यते। तो सर्व अस् अत्र जससि इति सूत्रम् आगच्छति। किं जसः सि इति सूत्रम् आगच्छति। तर्हि अत्रापि सि इत्यत्र सकारस्य ल स क्व तद्धिते इति सूत्रेण प्रत्यय आदि सकारः अस्ति, तालव्य सकारः, तस्य इत्संज्ञायां तस्य इत्संज्ञा कृते सति तस्य लोपः इति सूत्रेण लोपे कृते सर्व इ इति अवशिष्यते। सर्व इ इति अवशिष्यते। परम एवं चिन्तनीयं जसः सि कदा भवति। इतः जसः सि इति सूत्रेण जस् स्थाने सि कदा भविष्यति इत्यपि चिन्तनीयम्। जसः सि इति सूत्रस्य अर्थः एवमस्ति न, अदन्तात् सर्वनाम। अतः यदा जसः सर्व जस् अस्ति तदा सर्व जस् इत्यत्र सर्व इत्यस्य सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनाम संज्ञायाः विधानम् अस्ति। अतएव सर्वादीनि सर्वनामानि। तो सर्वादि गणे यः पठिता तदि साक्षात् सर्व शब्द एव अस्ति। अस्य प्रातिपदिक संज्ञायाम् अस्य सर्वादि गणे पठितत्वात् सर्वनाम संज्ञा जाता सर्व इत्यस्य। तो सर्वादीनि सर्वनामानि इत्यनेन सर्वनाम संज्ञा यदा जाता तदा एव सर्व अस् इति अस्ति। तर्हि अस् किमस्ति अत्र सर्वनाम संबंधी अस्ति। अतः जससि तो सर्व अदन्तात् सर्वनाम्नात् अदन्त सर्वनाम किमस्ति सर्व अस्ति। ततः परम जस् संबंधी अस् अस्ति। अतः तस्य स्थाने किं भविष्यति सर्वादेशः अनेकाल अस्ति। पूर्वस्य स्थाने स्यात् परस्य स्थाने स्यात् इति नास्ति। अनेकालत्वात् सर्वादेशः। सि इति अनेकाल अस्ति, वर्णद्वयम् अस्ति। वर्णद्वय प्रभावात् अनेकालत्वात् सि अस् इति संपूर्णस्य स्थाने सि आदेशे कृते सति सर्व सि इति जाते। लसक्व तद्धिते इति सूत्रेण सकारस्य संज्ञायां तस्य लोपः इति सूत्रेण लोपे कृते सर्व इ आदिगुण इति सूत्रेण गुणे कृते सर्वे इति रूपं सिद्धम्। सर्वे सर्वः सर्वौ सर्वे सर्वनाम संज्ञायाः एतावदेव फलम्। नो चेत् रामः रामौ रामाः अकारान्तं पुल्लिंगम् अस्ति सर्वशब्द और सर्वादि गणे ये तत्र अस्ति ते सर्वे त्रिषु लिंगेषु प्रायः भवन्ति। त्रिषु लिंगेषु है न, सर्वः सर्वौ सर्वे है। तो अनेन प्रकारेण पुल्लिंगे इदानीं वयं चर्चां कुर्मः। तो अस्मिन् सत्रे सर्वे इति सर्वनाम संज्ञायाः फलम्। यदि सर्वनाम संज्ञा न भवति चेत् जसासि इति सूत्रस्य प्रवृत्तिः एव न भविष्यति। अतः सर्वनाम संज्ञायाः एतत् फलं सर्वः सर्वौ सर्वे। अस्माकम् अभ्यासः भवति यथा रामः रामौ रामाः परं सर्वनाम संज्ञायाः प्रभावात् सर्वः यदपि सर्वशब्दापि अकारान्तः सर्वशब्दोऽपि अकारान्तः। अतः सर्वः सर्वौ सर्वे इति भवति। जससि इति सूत्रं तत्र स्पष्टतया स्मरणीयम्। अनेनैव प्रकारेण सर्वं यथा रामं सर्वौ यथा तत्र अस्ति एव सर्वान् तथा यथा रामान् सर्वशब्दे तथैव अस्ति। परम अग्रे है न किमस्ति सर्वेण सर्वाभ्यां सर्वैः तत्समानमेव अस्ति। इदानीं सिद्धम् अस्ति। इदानीं करणीयम् अस्माकं रूपसिद्धि सर्वस्मै। यथा रामाय आसीत् चतुर्थी एकवचनी तो सर्वशब्दात् अर्थवद धातुर प्रत्यय इति प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञायां ततः सर्वादीनि सर्वनामानि इति सूत्रेण सर्वशब्दस्य सर्वनाम संज्ञा अपि जाता। तथा प्रातिपदिक संज्ञा अस्ति एव। प्रातिपदिक संज्ञायाः प्रभावात् तत्र सौजस्मौ षष्ठाभ्यां विस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोसां ङियो सुप् इति सूत्रेण किं चतुर्थी एकवचन विवक्षायां ङे विभक्तौ तो सर्व ङे। अतः सर्वशब्दस्य किमस्ति सर्वशब्दस्य इदानीं सर्वनाम संज्ञा अस्त्येव। अतः सूत्रम् आगच्छति। अत्र ङे अस्ति।
ङे तत्र लस क्व तद्धिते प्रत्ययाद्याः लस कवर्गाः कवर्गे ङकारः अस्ति अत्र संज्ञायां तस्य लोपः इति लोपे तो सर्व ए इति अस्ति सर्व ए इति अस्ति तो सर्व ए इति अस्ति तो सर्वनाम्नः स्मै इति आगच्छति किम् आगच्छति सूत्रं सर्वनाम्नः स्मै सर्वनाम्नः स्मै अतः सर्वनाम्नो ङेः स्मै अदंत अकारांत सर्वनाम से परे यदि ङे हो तो उसकी जगह स्मै ये आदेश होता है स्मै अपि अनेकालत्वात् सर्वादेश होगा तो संपूर्ण ङे के स्थान में होगा। यद्यपि ङकार की संज्ञा करने से ये है तो ये के स्थान में ये अपना हो गया स्मै स्मै इति आदेशे कृते सम्यक् एव अस्ति सर्वस्मै अत्र किमपि न चिन्तनीयम् सर्वस्मै ङे स्थाने स्मै इति कृते सर्वस्मै इति रूपं सिद्ध्यति। तो सर्वस्मै स्मै इति आदेशे सर्वनाम्नः स्मै इति सूत्रेण स्मै आदेशे कृते तो सर्वस्मै इति रूपं सिद्ध्यति। अनेनैव प्रकारेण सर्वाभ्यां सर्वशब्दस्ति और किमस्ति सर्व अस्ति सर्वशब्दात् चतुर्थी द्विवचन विवक्षायां तत्र भ्याम् इति आगतं सर्वभ्याम् अस्ति अत्र किं भविष्यति सर्वनाम्नः तत्र किमस्ति सामान्य रूपेण तत्र दीर्घे कृते सति सर्वाभ्यां सर्वेभ्यः अत्र बहुवचने झल्येत् इति सूत्रेण एकारे कृते तत्र ययादि सुप् परतः सर्वाभ्याम् इत्यत्र सुपि च इति सूत्रेण दीर्घे कृते अनेन प्रकारेण सर्वस्मै सर्वाभ्यां सर्वेभ्यः सर्वस्मात् इति अस्ति। इदानीं किमस्ति सर्वस्मात् तो सर्वस्मात् इत्यत्र सर्वशब्दात् पंचमी एकवचन विवक्ष प्रातिपदिक संज्ञा सर्व अर्थवद धातुर प्रत्यय प्रातिपदिकमिति सूत्रेण प्रातिपदिक संज्ञायां सत्यां पंचम्यैकवचन विवक्षायां ङसि अनुबंध लोपे तो ङसि इत्यत्र अनुबंध लोपे कृते तस्य लोप अनुबंध लोपे अर्थात ङकारस्य लसक्व तद्धिते इकारस्य उपदेशे जनुनासिक इति सूत्रेण तर्हि यत्र किम् अवशिष्यते अस् इति अवशिष्यते तो सर्व अस् अस्ति। तो सर्व अस् अस्ति यत्र सर्व इति शब्दस्य सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनाम संज्ञायां सत्याम् आमि किमस्ति ङसि ङयोः ङसि ङयोः स्मात्स्मिनौ ङसि ङयोः स्मात्स्मिनौ तो ङसि ङयोः स्मात्स्मिनौ इति सूत्रेण किं भवति अतः सर्वनाम्नः एतयोरेतौ स्तः सर्वस्मात् अगर अदंत सर्वनाम से परे एतयोः केतयोः कयोः तो ङसि ङयोः ङसि और ङी स्मात् और स्मिन् ङसि इत्युक्ते पंचमी एकवचने ङी इत्युक्ते सप्तमी एकवचने तो ङसि स्थाने स्मात् भवति और ङी इति स्थाने स्मिन् भवति। परम सर्वनाम संज्ञा यत्र भवति अदन्तात् सर्वनाम्नात् तो अत्र अदन्त सर्वनाम अस्ति सर्व ततः परम अस्ति अस् ङसि संबंधी अस्ति अतः तत् स्थाने स्मात् आदेशे कृते सामान्यतः सर्वस्मात् सर्वाभ्यां सर्वेभ्यः सर्वस्य सर्वयोः सर्वेषाम् अत्र चिन्तनीयं सर्वेषां सर्वशब्दात् प्रातिपदिकात् किं भवति अत्र षष्ठी बहुवचन विवक्षायां तो ङस् ओस् आम् इति षष्ठी बहुवचन विवक्षायाम् आम् विभक्तौ तो सर्व आम् इति जाते सर्वशब्दस्य सर्वादीनि सर्वनामानि इति सूत्रेण प्रातिपदिक संज्ञायां सर्व आम् इति अस्ति। तो अत्र किं जातम्
आमि सर्वनाम्नः सुट् इति सूत्रमस्ति। आमि सर्वनाम्नः सुट्। अत्र किमस्ति? आमि इति सप्तम्यन्तं, सर्वनाम्नः इति पञ्चम्यन्तं, सुट् इति प्रथमान्तं। तो त्रिपदमिदं सूत्रम्। अस्य अर्थः क्या? तर्हि अवर्णान्त से परे सर्वनाम से विहित को, विहित जो आम है, सर्वनाम से विहित जो प्रत्यय, उसको सुट का आगम होता है। आम को आमी सर्वनाम न सुट स्पष्टमेव अस्ति। आमी परतः आम को सुट का आगम होता है यदि वह आम अदंत सर्वनाम, उस आम का विधान अदंत सर्वनाम से किया हो तो। अवर्णांत आमी अवर्णांतात् परस्य सर्वनाम्नो विहितस्य आमः सुडागमः। अवर्णांत सर्वनाम से विहित जिसका विधान हुआ हो, ऐसा यदि आम हो तो उस आम को सुट का आगम होता है। तो किम जातम? सुट आगमे सुट आद्यन्तौ टकितौ कुत्र भवेत् आगमः? पूर्वम् आमतः पूर्वम् अथवा परम तर्हि टित्कितौ यस्योक्तौ क्रमात् आद्यन्तावयवौ स्तः। अर्थात तत्र आद्यन्तौ टकितौ टित् यः आदेशः स पूर्वावयवः भवति। अतः आमतः पूर्वम् आगमिष्यति सर्वसुट् आम। अनुबन्धलोपे टकारस्य अलन्त्यमिति सूत्रेण संज्ञायाम् अथ च उकारस्य उपदेशे जनुनासिक इति सूत्रेण संज्ञायाम् तस्य लोपा इति लोपे कृते। तो सर्व सा और आम अत्र किं भवति? तो सर्व स आम इति भवति। अत्र किमस्ति? बहुवचने झल्लेत्, बहुवचने झल्लेत्, झलादि बहुवचन परे रहते। तो अत्र किमस्ति? इदानीं झल्त्वमस्ति, स आम, तो झलादि बहुवचन परे रहते। तो आम ऐसे सा से पूर्व एत्व का आगम हो जाएगा, तो सर्व के आकार के स्थान में ए हो जाएगा। सर्व इत्यत्र वकारोत्तरवर्ती रेफोत्तरवर्ती वकारोत्तरवर्ती यह अकारः तस्य स्थाने एत्वे कृते सर्वेषाम्। अत्र किमस्ति? आदेश प्रत्यययोः, आदेश प्रत्यययोः एत्वे कृते सर्वे एतत् सूत्रमागतम्। आदेश प्रत्यययोः अनेन सूत्रेण किं कृतम्? अनेन सूत्रेण प्रत्यय संबंधी यह सकारः अथवा आदेश रूपी यह सकारः। तो अत्र कीदृक् सकारः? सुट् आदेश रूपेण आगम रूपेण आगतः यह सकारः, अथवा प्रत्ययेन यद् आगतं तद्वदेव स्थानिवद्भावः एव अस्ति तथा। तो तत्र तस्य सकारत्वेन सकारस्य मूर्धन्यादेशे कृते ए सर्वेषाम् इति रूपसिद्धिः। सर्वेषाम् अनेनैव प्रकारेण सर्वस्मिन् सर्वशब्दात् अर्थवदधातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञायां सत्यां ततः किं भवति? सप्तमी एकवचन विवक्षायां ङी इति आगतं सर्व ङी अनुबन्धलोपे कृते। अत्र ङकारस्य लशक्व तद्धिते सूत्रेण संज्ञायां सत्यां तस्य लोपा इति सूत्रेण लोपे कृते। तो लोपे कृते सर्व ई इति अस्ति। तो अत्र किं जातं? सूत्रमस्ति न ङसि ङयोः स्मात् स्मिनौ, ङसि ङयोः स्मात् स्मिनौ। तो स्मिन् आदेशः भवति ङी इति स्थाने। तो सर्व ई अस्ति, ङी संबंधी ई अस्ति, अतः तस्य स्थाने किं भवति? स्मिन् आदेशे कृते। तो सर्वस्मिन् साक्षादेव जातम् ई स्थाने स्मिन् आदेशे कृते सर्वस्मिन् वर्ण सम्मेलने सर्वस्मिन् इति रूप सिद्धिः। अनन्तरं सर्वस्मिन् अनन्तरं शेषं रामवत्। शेषाणि सर्वाण्यपि रूपाणि सर्वशब्दस्य रामवदेव भविष्यन्ति। सर्वनामसंज्ञायाः एतावदेव फलम्। यत्र यत्र एतेषां सूत्राणां प्रवृत्तिः सर्वनामसंज्ञायाः तदेव फलम्। अनेनैव प्रकारेण
शेषम रामवत् एवं विश्वादयः, एवं विश्वादयः सर्व विश्व उभ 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 उभयतरतम अन्य अन्यतर एवमेव सर्वेषां रूपाणां सिद्धि भविष्यति। इदानीम् आगतम् उभौ, उभौ उभौ उभाभ्याम् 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 उभयोः उभयोः उपसप्तम् उपशब्दस्य नित्यं द्विवचने प्रयोगः। अत्र नित्यं द्विवचने प्रयोगः। तो अरे इतः पूर्वम् अस्माकं रूपाणि एवं भविष्यन्ति सर्वः सर्वौ सर्वे, सर्वं सर्वौ सर्वान्, सर्वेण सर्वाभ्यां सर्वैः, सर्वस्मै सर्वाभ्यां सर्वेभ्यः, सर्वस्मात्, अत्र सर्वस्मात् सर्वाभ्यां सर्वेभ्यः, सर्वस्य सर्वयोः सर्वेषां, सर्वस्मिन् सर्वयोः सर्वेषु, और हे सर्व हे सर्वौ हे सर्वे। अनेनैव प्रकारेण विश्वः विश्वौ विश्वे, विश्वं विश्वौ विश्वान्, विश्वेन विश्वाभ्यां विश्वैः, विश्वस्मै विश्वाभ्यां विश्वेभ्यः, विश्वस्मात् विश्वाभ्यां विश्वेभ्यः, विश्वस्य विश्वयोः विश्वेषां, विश्वस्मिन् विश्वयोः विश्वेषु, हे विश्व हे विश्वौ हे विश्वे। अनेनैव प्रकारेण अन्येषामपि रूपाणि प्रचलिष्यन्ति। सिद्धि प्रक्रिया अपि तद्वदेव। तो उपशब्दो नित्यं द्विवचनान्तः, उपशब्दस्य नित्यं द्विवचने प्रयोगः। उपशब्दस्य रूपाणि एकवचने बहुवचने च न भवन्ति। अनेन प्रकारेण प्रथमा द्वितीया विभक्तौ उभौ उभौ द्विवचने, तृतीया चतुर्थी पंचमी विभक्तौ उभाभ्याम् उभाभ्याम् उभाभ्याम्, षष्ठी सप्तमी विभक्तौ उभयोः उभयोः इति भविष्यति। तो अनेनैव प्रकारेण तो उपशब्दम् अस्ति। उपशब्दस्य अर्थवदधातुर प्रत्यय प्रातिपदिकमित्यनेन प्रातिपदिक संज्ञायां द्वे तत्र सौजस्मौट् इति सूत्रेण तथा द्वेकयोर् द्विवचनैकवचने इति सूत्रस्य निर्देशेन नियमेन तत्र द्वित्वविवक्षायां औ इति आगच्छति। तो उभ औ स्वरूपाणाम् एकशेषे एक विभक्तौ इति सूत्रेण एकशेषे कृते उभ औ अत्र किं भविष्यति? उभ औ अस्ति। तो प्रथमयो पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घे प्राप्ते नादिचित्तेन निषेधे ततः परं किम् आगच्छति? वृद्धिरेचि इति सूत्रेण वृद्धौ उभौ इति सिद्ध्यति। तो उभौ तथैव सर्वाणि रूपाणि तदनुगुणमेव भविष्यन्ति उभाभ्याम् उभाभ्याम्। तस्येह पाठोपजर्थः। उभ शब्द अत्र किमर्थं पठितः? सर्वादिगणे। तो उप शब्द का सर्वादिगण में पाठ अकच प्रत्यय के लिए है। तस्य फलम् अस्ति, तथैव नास्ति, नो चेत् का आवश्यकता? यदि अस्य एवमेव अस्ति तत्र प्रयोगः तो भविष्यति एव, अन्येषामपि तत्र परिगणनम् अस्ति, तत्र अस्य का आवश्यकता? तस्य फलम् अस्ति। अव्यय सर्वनाम अकच प्राक्तेः एकं सूत्रम् आगच्छति। अव्यय संज्ञक शब्द और सर्वनाम संज्ञक शब्दों से अकच प्रत्यय करता है। अकच विधानम कदा भविष्यति? यदा सर्वादिगणे पठितः स्यात्, सर्वनाम संज्ञकः स्यात् अथवा अव्ययगणे पठितः स्यात्। अतः अव्यय सर्वनाम अकच प्राक्तेय सूत्र से अव्यय संज्ञक शब्द और सर्वनाम संज्ञक शब्दों से अकच प्रत्यय करता है। उब की सर्वनाम संज्ञा का फल उक्त सूत्र से अकच करके उबकौ इति सिद्धि है। नोचेत सर्वादिगण में आवश्यकता क्या थी? अब द्विवचन में ही रूप चलाना है, तो द्विवचन में तो सर्वनाम संज्ञा का कोई प्रयोग ही का आवश्यकता? द्विवचने तो सर्वनाम संज्ञायाः फलं किम? सर्वनाम संज्ञायाः फलं तो एवम् अस्ति। प्रथमा बहुवचने जससि, अनन्तरं किमस्ति? तत्र चतुर्थी विभक्तौ
स्मात्स्मिनौ अस्ति न, तत्र सर्वनाम्नस्मै एतदस्ति, चतुर्थी एकवचने अस्ति, अनन्तरं पंचमी एकवचने और सप्तमी एकवचने, अथ च षष्ठी बहुवचने। अत्र सर्वनाम संज्ञायाः फलमस्ति। तर्हि किमर्थम् अत्र द्विवचने तु कुत्रापि नास्ति, तस्य प्रयोगः एव नास्ति, किमर्थं संज्ञा? तदा उक्तं यत् अत्र अकच विधानं न भवेत्। यदि उपशब्दस्य सर्वादिगणे पाठः न भवेत् चेत् न भविष्यत्, तर्हि अत्र अकच इति सूत्रस्य प्राप्तिरपि न भविष्यत्। अतः तदर्थम् अत्र पाठः सर्वादिगणे अस्य निवेशः कृतः। तस्य फलं किं? तो उभकौ, तस्य किं भवति? उपशब्दस्य द्विवचनम्, उभयशब्दस्य द्विवचनं नास्ति। उभयशब्दस्य द्विवचनं नास्ति। उभयः उभये इति भविष्यति। उभयः उभये इति भविष्यति। उभयेन, है न, उभयः उभये इति भविष्यति। उभयम् उभयान्, उभयेन उभयैः, उभयस्मै उभयेभ्यः, उभयस्मात् उभयेषाम्, उभयस्मिन् उभयेषु। हे उभये, हे उभये। अत्र द्विवचनं नास्ति। उभय शब्दस्य, उपशब्दस्य प्रथमा उपशब्दस्य एकवचनं बहुवचनं नास्ति, उभय शब्दस्य द्विवचनं नास्ति। तो अत्र अनेनैव प्रकारेण किं भविष्यति? उभय शब्दस्य रूपाणि उभयः उभये, उभया इति अस्ति यो प्रातिपदिक संज्ञायां सुरुत्व विसर्गे कृते। उभयः उभये, उभय शब्दात् प्रथमा बहुवचने उभय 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 जस् सर्वरूपाणाम् एक से एक विभक्तौ अनुबन्धलोपे कृते उभय अस्। तो अत्र किं भवति? उभय अस् इत्यत्र जसस्सि इति सूत्रेण जसस् उभय इत्यस्य सर्वनाम संज्ञायां सर्वादिगणे पठितमस्ति। यथा सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनाम संज्ञायां तस्य फलं किमस्ति? तो तस्य उभय जसस्सि इति सूत्रेण जस् स्थाने सि आदेशे, अस् स्थाने सि आदेशे अनुबन्धलोपे उभय इ आद्गुण इति सूत्रेण गुणे कृते उभये इति। तदनुगुणमेव उभयमस्ति। अमिपूर्व इति सूत्रेण पूर्वरूपे कृते उभयम्, उभयान् अपि तथैव अस्ति, है न। पूर्व तत्र उभयान् उभय अस्ति पूर्वसवर्ण दीर्घे कृते, तस्मात् शसो नपुंसि इति सूत्रेण सस् इति सकारस्य नकारे कृते उभयान्। अत्र यद्यपि उभयान् अत्र अट्कुप्वाङ् नुम्बवायपितिने इति सूत्रेण अणत्वे प्राप्ते, परं तत्र पदान्त न पदान्तस्य पदान्तमिके नकार को नहीं होगा इति सूत्रेण निषेधे कृते नकार एव तिष्ठति। अथैव तथैव उभयेन, उभय टाङ्गसिंहसामिनाच्य इति सूत्रेण इन कृते आद्गुण इति सूत्रेण गुणे कृते उभयेन इति जातम्। अत्र ओहो एवमस्ति उभयान्। अत्र एवं न चिन्तनीयम्। अत्र अट्कुप्वाङ् नुम्बवाय इति सूत्रस्य प्रवृत्तिरेव नास्ति। यतो हि रेप सकारात् परं या नकारः तत्र भवति, अत्र तो उभय शब्दे तथा नास्ति, प्राप्ति एव नास्ति इति न चिन्तनीयं। क्षम्यताम्। अनेनैव प्रकारेण उभयेन अत्रापि टाङ्गसिंहसामिनाच्य इति सूत्रेण टकार आ इत्यस्य इन कृते सति आद्गुण इति सूत्रेण गुणे उभयेन तथैव उभयैः अतो भिस ऐस् इति सूत्रेण भिस् स्थाने ऐस् आगमे सस्य ऋत्वे विसर्गे तो उभयैः उभयस्मै। अत्र उभय शब्दात् ङे चतुर्थी एकवचन विवक्षायाम् ए ङे अनुबन्धलोपे उभय ए सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनाम संज्ञायां सत्यां सर्वनाम्नस्मै अदन्तात् सर्वनाम्नः ङे स्थाने स्मै इति आदेशः सम्यगेव तत्र उभयस्मै मेलनेन उभयस्मै इति जातम्। अनेनैव प्रकारेण उभयेभ्यः उभय शब्दात् चतुर्थी एकवचन प्रातिपदिकात् चतुर्थी बहुवचन विवक्षायां ङेभ्यां भ्यस् भ्यस् इति जाते सति उभय भ्यस् अनुबन्ध उभय भ्यस् इति अस्ति। तो उभय भ्यस् अस्ति, यद्यपि अत्र इत्संज्ञा प्राप्ति भवति परं न विभक्तौ तुस्मा इति सूत्रेण निषेधे कृते उभय भ्यस् अस्ति। अत्र बहुवचने झल्येत् इति सूत्रेण झलि परतः
यह अकार अदंत शब्द तस्य अकारस्य स्थाने एत्वे कृते उभयेभ्यः सस्य ऋत्वे विसर्गे उभयेभ्यः इति रूपं जातम्। उभयस्मात् उभय शब्दात् पंचमी एक प्रातिपदिकात् पंचमी एक वचन विवक्षायां ङसि विभक्तौ अनुबंध लोपे उभय अस् उभय शब्दस्य सर्वादीनि सर्वनामानि इति सूत्रेण प्रातिपदिक सर्वनाम संज्ञायां सत्यां तो सर्वनाम संज्ञा यदि भवति तर्हि किं फलं तो ङसि ञोः स्मात् स्मिनौ इति सूत्रेण ङसि स्थाने स्मात् इति आदेशे कृते तो उभयस्मात् इति सिद्धिः। उभयेभ्यः तथैव अस्ति उभयस्य तथैव अस्ति तत्र टाङ् ङसि ङसामि नात्स्यः इति सूत्रेण टाङ् ङसि ङस् तो ङस् स्थाने स्य आदेशे कृते उभयस्य उभयेषाम् अत्र उभय शब्दात् षष्ठी बहुवचन विवक्षायाम् आम् उभय आम् इति अस्ति। तत्र सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनाम संज्ञायां तत्र उभय अस्ति तो उभय आम् अस्ति। आमि सर्वनाम्ना सुट् इति सूत्रेण सुट् आदेशे कृते तो सुट् आगमे तो आम्ता पूर्वं भवति वर्ण सम्मेलने अनुबंध लोपे वर्ण सम्मेलने उभय साम अत्र बहुवचने झल्येत् इति सूत्रेण उभय इत्यत्र याकार तत् स्थाने एत्वे कृते उभये साम आदेश प्रत्यययोः इति सूत्रेण तत् सकारस्य मूर्ध्न्यादेशे कृते उभयेषाम् इति रूपं सिद्ध्यति। तथैव उभयस्मिन् उभय शब्दात् प्रातिपदिकात् सप्तमी एकवचन विवक्षायां ङि विभक्तौ अनुबंध लोपे उभय ई तत्र उभय शब्दस्य सर्वनाम संज्ञायां सत्यां तत्र ङसि ञोः स्मात् स्मिनौ तत्र ङि स्थाने स्मिन् आदेशे उभयस्मिन् इति रूपसिद्धि। तथैव उभयेषु उभय शब्दात् षष्ठी बहुवचन सप्तमी बहुवचन विवक्षायां सुप् विभक्तौ उभय सुप् अनुबंध लोपे उभय सु तत्र किं भवति तत्र उभय इत्यत्र बहुवचने झल्येत् इति सूत्रेण अकारस्य स्थाने एकारे कृते तत्र आदेश प्रत्यययोः इति सूत्रेण किं भवति तत्र मूर्ध्न्यादेशे कृते उभयेषु इति सिद्ध्यति। डतर डतमौ प्रत्ययौ प्रत्ययग्रहणे अग्रे आगच्छति डतर डतमौ प्रत्ययौ प्रत्ययग्रहणे तो डतर डतमौ प्रत्ययौ प्रत्ययग्रहणे तदन्तग्रहणमिति तदन्ताग्राह्याः। डतर डतमौ प्रत्ययौ डतर डतम ये प्रत्यय हैं और प्रत्ययग्रहणे तदन्तग्रहणमिति पदान्ताग्राह्याः। तो अत्र किमस्ति तो डतर डतमौ प्रत्ययौ और प्रत्ययग्रहणे तदन्तग्रहणमिति तदन्ताग्राह्याः। सर्वादिगण में पांचवें और छठे हैं डतर और डतम तो ये प्रत्यय हैं। प्रत्ययग्रहणे तदन्तग्रहणम यह एक परिभाषा है। तो प्रत्यय के ग्रहण से प्रत्ययांत तदादि का भी ग्रहण हो जाएगा। प्रत्यय ग्रहणे तदंत ग्रहणम ये नियमः तो लिए जाएंगे। तो डतर और डतम ये दोनों प्रत्ययांत ही लिए जाएंगे। तो ये तो ही डतर डतमौ प्रत्ययौ। अब यहाँ पढ़ दिए सर्वादिगण में डतर और डतम तो डतर और डतम तो प्रत्यय ही। तो प्रत्यय की लिए हम क्या करेंगे तो कहते नहीं प्रत्यय ग्रहणे तदंत ग्रहणमिति तदंताग्राह्याः तदंतों का ग्रहण होगा। तो ऐसी स्थिति में तो डतर डतम प्रत्ययांत ही लिए जाएंगे। केवल डतर डतम मूलतः नहीं लिए जाएंगे। डतर डतम प्रत्ययांत ही शब्दों का यानी पदों का ग्रहण होगा। नेम इत्यर्थे अतः एव लिखितम डतर डतमौ प्रत्यय ग्रहणम किमर्थम अत्र तो प्रत्ययांत प्रत्यय ग्रहणे तदंत ग्रहणम ईशा परिभाषा अतः तत्र प्रत्ययांत ग्रहणानामेव ग्रहण प्रत्ययांताः एव गृह्यन्ते प्रत्ययांत ही लिए जाएंगे। नेम इत्यर्थे अग्रे अस्ति न तो तत्र के नेम इत्यर्थे सर्वपर्यायस्तुल्यपर्यायस्तु न यथासंख्यमनुदेशः समानामिति ज्ञापकात् अत्र आगच्छति।
तो प्रत्यांत ही लिए जाएं तो किम, यत, तद, एक, इन 4 शब्दों में डतर डतम प्रत्यांत रूप देखे जाते हैं। कतमः, हैं, यतमः, हैं, तो कतर कतम, अनेन यतर यतम, ततर ततम, अनेन प्रकारेण किम, यद, तद और एक, एकतर, एकतम, तो डतर डतमांत ये 4 प्रायः देखे जाते हैं, तो इनको हम लेंगे। इनके रूप भी सर्व शब्द के समान चलेंगे, केवल कतर शब्द के रूप ही हम यहाँ एक बार पढ़ते हैं, बाकी सभी के इसी प्रकार से चलेंगे। तो यहाँ ये विशेष पाणिनि ने प्रयोग के लिए, प्रयोग की दृष्टि से ये जो भी किया है बहुत ही वैज्ञानिक है, क्योंकि हम पहले कहते आए केवल प्रत्यय का कुछ प्रयोग नहीं होता है, प्रत्यय तो किसी के साथ जुड़ेगा तभी होगा। इसीलिए उन्होंने कहा केवल एक तरह से उस प्रत्यय तो तभी सार्थक है, प्रत्यय तभी कुछ विशिष्ट उसकी विशेषता है जब वो किसी शब्द से जुड़ता है। उसका प्रयोग यहाँ क्यों किया, तो कहते नहीं ये प्रत्यय स्वाभाविक है, प्रत्यय कह दिया। यदि किसी मनुष्य का नाम ले दिया तो अपने आप ही पता लग जाएगा कि वस्तुतः ये मानव है, संस्कारी है। अस्तु तावत् अन्य में अद्य अग्रिमे सत्रे अस्माकम् अन्यत्र कुत्रचित् व्यस्तता अस्ति, अतः अत्रैव विरमामः। सर्वेषां यत्र आगताः तेषां सर्वेषां स्वागतम्, अभिनन्दनं, सर्वेपि धन्यवादार्हाः। अस्तु, सर्वे सुखिनः भवन्तु। तो एतद्धिया सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।